श्री लघु विष्णु सहस्रनाम स्तोत्रम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः दामोदरो हृषीकेशः पद्मनाभो जनार्दनः विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयम्। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयम्। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयम्। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्। अलं नाम सहस्रेण केशवोऽर्जुनमब्रवीत्। शृणु मे पार्थ नामानि यश्चतुष्यामि सर्वदा। केशवः पुण्डरीकाक्षः स्वयंभूर्मधुसूदनः। दामोदरो हृषीकेशः पद्मनाभो जनार्दनः। विश्वक्सेनो वासुदेवो हरिर्नारायणस्तथा। अनन्तश्च प्रबोधश्च सत्यः कृष्णः सुरोत्तमः। आदिकर्ता वराहश्च वैकुण्ठो विष्णुरच्युतः। श्रीधरः श्रीपतिः श्रीमान् पक्षिराजध्वजस्तथा। एतानि मम नामानि विद्यार्थी ब्राह्मणः पठेत्। क्षत्रियो विजयस्यार्थे वैश्यो धनसमृद्धये। नाग्निराजभयं तस्य न चोरात्पन्नगाद्भयं। राक्षसेभ्यो भयं नास्ति व्याधिभिर्नैव पीड्यते। इदं नाम सहस्रं तु केशवेनोद्धृतं स्तवम्। उद्यधृत्य चार्जुने दत्तं युद्धे शत्रुविनाशनम्।